हरि ओम। व्याख्याकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतस्मि मुनित्रयं सर्वेषां कृते सुस्वागतम। सम्प्रति संधिकार्य विषये अस्माकं आलोचनं भविष्यति। प्रथमोध्याये संधिकार्यस्य किं तावत् स्वरूपं तद्विषये अस्माकम् आलोचना जाता। सम्प्रति संधिकार्यस्य कः भेदः, संधिकार्यं कुत्र विधीयते, संधिकार्यस्य प्रयोगः कथं भवति, एतत् सर्वम् आधारीकृत्य अस्माकम् आलोचनं भविष्यति। तर्हि प्रागेव अस्माकम् आलोचनं जातं संधिकार्य तत्र कुत्र जायते इति। भवन्तः सर्वे जानन्ति यत्र कस्यचित् वर्णस्य उच्चारणात् अनन्तरम् अपरस्य वर्णस्य अर्धमात्राधिककालस्य व्यवधानं जायते तत्रैव संधिकार्यं जायते। यदि वर्णयोर्मध्ये अर्धमात्रात् न्यूनाधिककालस्य व्यवधानं भविष्यति तत्र एव संहिताकार्यं संधिकार्यं वा भविष्यति। तत्र मात्रा इति उच्यते, अर्थात यदि अर्धमात्रिकस्य कालस्य तर्हि मात्राशब्दस्य कः अर्थः इति चेत् उच्यते अक्षी पक्ष्मोपलक्षितकालं कालः मात्रा भवति। अस्माकं अक्षी पक्ष्मोपलक्षितः यः कालः जायते तत्सः काल एव मात्रात्वेन व्यवह्रियते। वर्णोच्चारणकालः एव मात्रा। भवन्तः सर्वे जानन्ति तत्र अर्धमात्रिकस्य कालस्य यदि व्यवधानं तत्रैव संधिकार्यम्। एवं प्रकारेण मात्राशब्दस्यापि कश्चित् अर्थः जायते। तत्र उच्यते यथा हि अंगुष्ठितर्जनयोर्मध्ये काचन नाड़ी विद्यते। तत्र नाड़ीक्षेत्रे यः प्रस्फुरणं जायते सः प्रस्फुरणं तत्र एकमात्रिकस्य कालस्य आधारे इति केचित् वदन्ति। यद्वा भवतु अर्धमात्रिकस्य कालस्य अत्र संधिकार्ये संहिताकार्ये वा प्रयोजनं विद्यते। एवं तर्हि पश्यामः संधिकार्यस्य व्यवहारः केन प्रकारेण वा भविष्यति इति। तर्हि उच्यते अस्माकं पाणिनिव्याकरणे संहिता इति कश्चित् अधिकारः वर्तते, तच्च विद्यते संहितायाम् इति। संहितायाम् इदं सूत्रं षष्ठोऽध्यायस्य प्रथमपादस्य द्विसप्ततिसूत्रं वर्तते। अस्मात् सूत्रात् आरभ्य पारस्करप्रभृतिनी च इति सूत्रं यावत् संहितायाः अधिकारः वर्तते। तत्र षष्ठाध्यायस्य प्रथमपादस्य शताधिकं सप्तपञ्चाशत् इति सूत्रं यावत् संहितायाः अधिकारः वर्तते। अस्मिन् सूत्राधिकारे पठितानां सूत्राणां संहिताप्रयोगः भविष्यति। एवमपि संहिताधिकारः द्वितीये अष्टाध्याय्यां द्वितीयप्रकरणे वर्तते, तत्र उच्यते तयोर्जावचि संहितायामिति। अष्टमोऽध्यायस्य चतुर्थपादस्य अष्टषष्टिसूत्रात् आरभ्य अ इति सूत्रं पर्यन्तम् अपि संहितायाः अधिकारः वर्तते। अस्मिन् अधिकारे यानि सूत्राणि वर्तन्ते यज्जत्वा कार्यं जायते तत्र संहितायां कार्यमिति कथयितुं शक्यते। पुनरपि संहिताविषये अस्माभिः एका कारिका श्रीयते संहितैकपदे नित्या नित्या धातुपसर्गयो
नित्या समासे वाक्ये तु सा विवक्ष्याम अपेक्षते। अत्र उच्यते संहिता कार्यम कुत्र नित्या कुत्र अनित्या। कारिकानुसारं संधि कार्यस्य प्रयोग नित्येन विवख्यातः, अतएव उच्यते नित्य संहिता विवख्या संहिता इति। तत्र नित्य संहिता कुत्र जायते इति चेत् संहिता एकपदे नित्या। यदि एकपदीकरणं जायते एकपदीकरणं यत्र जायते तत्र संहिता नित्या। नित्या धातुपसर्गयो तत्र यत्र धातुपसर्ग कार्यम नित्या समासे यत्र समास कार्यम जायते तत्रापि संधि कार्यस्य नित्यत्वं कथयितुं शक्यते। अर्थात यत्र एकपदीकरणं भवति तत्र संधि कार्यस्य नित्यत्वं विद्यते। यथा चे अन इति चयन, अत्र चे अन अत्र एकपदीकरणं जायते। ची धातुः प्रत्ययेन सह एकपदीकरणं जायते, तत्रापि संधिकार्यं तत्र नित्यकार्यम् इति कथयितुं शक्यते। पुनश्च संधिकार्यं यथा भवति चे अय इत्यत्र एकपदीकरणे तत्र धातुपसर्ग इति कार्ये प्रैति इति प्रयति इति उदाहरणे अत्र धातुपसर्गयो कार्यं भवति, तत्रापि संधिकार्यं नित्यं भवति। समासेषु विद्यालय इत्यत्र विद्यालय इति समास, गजेन्द्र इत्यादि स्थलेपि समासकार्ये संधिकार्यस्य नित्यत्वम् उच्यते। अत्र उच्यते अस्यां कारिकायां तत्र एकपदीकरणम् इति उच्यते, पुनस्तु समासकार्यं विद्यते इति कथ्यते। तर्हि एकपदीकरणे किं समासस्य अंतर्भाव कथयितुं न शक्यते वा? नहि, तत्र उच्यते तत्र समासवाक्योर्मध्ये यत्र समासकार्यं भवति तत्रैव नित्यत्वं भवति, परन्तु वाक्ये संधिकार्यं विवख्यात भवति, यादृच्छिक भवति। अतएव वाक्यसमासमध्ये भेदं दर्शयितुं समासस्य पृथक् ग्रहणं भवति। अपि च गोबलिवर्धन्यायेन तत्र एकपदीकरण इति कथनेनापि पुनश्च समासग्रहणस्य तत्र प्रयोजनम् उच्यते। यद्वा भवतु अत्र एकपदीकरणे संधिकार्यं नित्यं, धातुपसर्गयोर्कार्ये संधिकार्यं नित्यं, समासकार्येपि संधिकार्यं नित्यं जायते। अत्र उच्यते तर्हि विवक्षितसंहिता कुत्र जायते इति चेत् वाक्ये एव विवख्यातः संधिकार्यं जायते। अर्थात तत्र एकपदीकरणं विहाय, धातुपसर्गं कार्यं विहाय, समासकार्यं विहाय यदा वाक्यस्य प्रयोजनं भवति, वाक्यमध्ये या संहिता विधीयते तत्र संहिताकार्यं विवक्षितः एव। विवक्षित नाम वक्तुः इच्छा विवक्षा। यदा वक्तुः इच्छा भवति तदानीं संधि भविष्यति, यदि वक्तुः इच्छा न विद्यते तत्रापि संधि न भवति। अतएव विवक्षित इति कथनेन विवख्यारूपेण तत्र यदा वक्तुः इच्छा भवति तर्हि स संधिकार्यं करिष्यति, संधिकार्यं कृत्वा कथयिष्यति, संधिकार्यमपि लिखिष्यति। सा तु वक्तु विवख्या भवति, इच्छाधीनं तत्र जायते। अतएव संधिकार्यस्य प्रयोग नित्यसंधित्वेन एकपदीकरणे, पुनश्च धातुपसर्गकार्यकरणे, पुनरपि तत्र समासकार्यकरणे समासविधानेपि संधिकार्यं तत्र नित्यं जायते।
अतएव वाक्ये तथा संधिकार्यं विवक्षित न अहम गच्छामि एवं रूपेण कथयितुं शक्यते, लेखितुमपि शक्यते, नाहं गच्छामि एवमपि कथयितुं शक्यते। तत्र इच्छाधीनं वर्तते, वक्तुः इच्छा तत्र विद्यते। पुनरपि केषांचित् फते संधि विकारी संधि अविकारी संधि इति प्रकारेण संहितायाः भेदं केचिदपि वदन्ति। विकारी संहिता अविकारी संहिता अर्थात यत्र संधिकार्ये विकार वर्णानां विकार जायते तत्रैव संधिकार्यस्य विकार संधिकार्यमिति तत्र कथयितुं शक्यते। यत्र संधिकार्ये विकार न जायते अविकारः जायते वर्णानां यथास्थिति तथैव रूपं जायते संधिकार्ये तत्र अविकारी संधि इति कथयितुं शक्यते। यथा उदाहरणं तत्र भवति विकार संधि विषये। तत्र विकारी यथा नदी अत्र इत्यत्र नद्यत्र इत्यत्र विकार संधि, गंगे अमु इत्यत्र गंगे अमु इति यथावत् विद्यते संधिकरणे अपि करणेन संधिकरणात् परमपि गंगे अमु इति जायते अविकारी संधि। अर्थात तत्र संधिकार्यात् पूर्वं यथारूपं विद्यते संधिकार्यकरणात् परमपि तथैव रूपं दृश्यते लभ्यते इति कृत्वा अविकारी संधि इति केषांचित् मते विकारी संहिता अविकारी संहिता च इति रूपेण तत्र भागोदयं विद्यते इति केचित् वैयाकरणाः वदन्ति। एवमपि तत्र श्रूयते सृष्टिस्थिति संहार रूपेण अपि तत्र संधिकार्यस्य भागत्रयं वर्तते इति केचित् वदन्ति। यदा सृष्टिकार्यं भवति यत्र वर्णयोः संधिकार्ये कस्यचित् अपरस्य वर्णस्य सर्जनं तत्र सृष्टिस्थिति। यथा नद्यम् इत्यत्र नदी इत्यत्र इकारस्य स्थाने तत्र यकार जायते, यकारस्य सर्जनं सृष्टि जायते, अतएव सृष्टिसन्धि इति कथ्यते। स्थिति संधि यदा भवति गंगे अमु इत्यादौ अपि स्थिति अर्थात गंगे अमु इति यथावत् रूपं विद्यते तथैव संधिकार्येपि विद्यते, अतएव अत्र स्थिति संधि। नाश विनाश संधि तु तत्र जायते यथा तत्र सृष्टिस्थिति संहार रूपेण लोपसाकल्यस्य इत्यादौ हर इह इत्यादि तत्र यकारस्य लोपः हरे इह अत्र यकारस्य लोपः जायते हर इह इति रूपं जायते लोपसाकल्यस्य इति सूत्रेण तत्र सृष्टिस्थिति संहार संधि इति कथयितुं शक्यते। एवं प्रकारेण बहुभागेन संधिकार्यस्य भेदत्वं वैयाकरणाः वदन्ति। एवं प्रकारेण श्रूयते तत्र पदसंधि विद्यते पद मध्यस्थ संधि इति विद्यते। प्रागेव भवति पदसंधि। पदसंहिता वर्तते। तदनन्तरं विद्यते पदसंहिता पुनश्च विद्यते पदमध्यस्थ संहिता। प्ररुच्छति इत्यादौ प्ररुच्छति इत्यादौ या संधि जायते तत्र पदमध्यस्थ प्ररुच्छति इत्यत्र या संहिताकार्यं तत्र पदमध्यस्थ एव संधिकार्यं जायते। पुनरपि संधि मध्ये भवति तत्र विष्णुस्त्राता इत्यादौ विष्णुस्त्राता इत्यादौ यत् संधिकार्यं विद्यते तत् पदान्तस्यैव संधिकार्यम्। एवं प्रकारेण पदान्ते संधिकार्यं पदमध्ये संधिकार्यम् इति एवं प्रकारेण संधि संहिता द्विविधा इति केचित् वदन्ति। तत्र वर्णान् संधिप्रक्रियायाः व्यवहारं दृष्ट्वा प्रयोगं दृष्ट्वा तत्र संधिकार्यस्य व्यवहारः इति कथयितुं शक्यते। पुनरपि तत्र दृश्यते अस्माकं लोपसंधि तत्र आगमसंधि तत्र विकारसंधि लोपागम विकारसंधि इति प्रकारेण तत्र केचित् भेदः अपि तत्र वदन्ति।
जत्र लोपकार्य संधिकार्येण लोपस्य विधानं तत्र लोपसन्धि, जत्र संधिकार्ये वर्णानाम् आगम तत्र आगमसन्धि, जत्र संधिकार्ये वर्णानां विकारः जायते तत्रापि विकारसन्धि इति कथयितुं शक्यते। पुनरपि लोपसन्धि इत्यपि लोप आगम वर्णस्य विकारः। एवं प्रकारेण लोपसन्धि, विकारसन्धि, आगमसन्धि, स्थितिसन्धि एवं प्रकारेण संहितायाः भेदः कथयितुं शक्यते इति केचित् वदन्ति। लोपरूपेण संधिकार्यम्, आगमरूपेण संधिकार्यम्, विकाररूपेण संधिकार्यं, तत्र स्थितिरूपेण च संधिकार्यं जायते इति केषाञ्चित् मतं विद्यते। परन्तु सर्वेषां वैयाकरणानां मतानुसारं संधि पञ्चधा भवति। अत्सन्धि, हळसन्धि, तत्र विसर्गसन्धि, प्रकृतिभावसन्धि, स्वादिसन्धि इति। अत्र अच् वर्णेन सह अच् वर्णस्य या संहिता तत्र अच् संहिताकार्यं, हळ वर्णेन सह हळ वर्णस्य अच् वर्णस्य वा यत् संहिताकार्यं तत्र हळ संधिकार्यं, तत्र विसर्गेण सह अच् वर्णस्य यः संधि स भवति विसर्गसन्धिकार्यं। पुनरपि तत्र प्रकृतिभाव नाम संधि पूर्वावस्थायां यद्रूपं विद्यते संधेः अनन्तरम् अपि तदेव रूपं विद्यते इति प्रकृतिभावसन्धि। तत्र अच् वर्णयोर्मध्ये अत्र प्रकृतिभावसन्धि जायते इति सिद्धान्तितः वर्तते। पुनरपि विद्यते अत्सन्धि तत्र विद्यते इति नाम अचा अचा संहिता ने अनम इत्यादौ ने अन इत्यादौ तत्र तत्र संधिकार्यं विद्यते तत्र अत्संहिता विद्यते। शुद्धीपस्य इत्यादि उदाहरणस्थलेपि अत्संहिताकार्यं विद्यते। तदैव तत्र प्रकृतिभाव गंगे अमु इत्यादौपि प्रकृतिभाव जायते। हळसन्धि तु तत्र हळसन्धिकार्ये तत्र व्यञ्जनवर्णेन सह तत्र व्यञ्जनवर्णस्य कार्यं भवति। षष्टिका इत्यादि सनच्चित इत्यादि षष्टिका इत्यत्र व्यञ्जनवर्णस्य व्यञ्जनवर्णेन सह प्रत्यङ्गात्मा इत्यत्र तत्र स्वरवर्णेन साकमपि संधिकार्यं जायते। एवं प्रकारेण सैषा इत्यादौ जा संधिकार्यं विद्यते। विष्णुस्तत्र इत्यादौ यत् विसर्गसन्धिकार्यं विद्यते। पुनरपि संधिकार्यं यत्र स्वादिसन्धि स्वादिषु सु इति स्वादीनां मध्ये यः संधिकार्यं जायते तत्कार्यं स्वादिसन्धिकार्यम् इति कथयितुं शक्यते। स्वादि प्रत्यय विकारमादाय स्वादि प्रत्यय विकारमादाय स्वादिसन्धि भवति। ससंभु इत्यादि प्रकारेण उदाहरण तत्सर्वं जायते। अतएव पंचधा संधि इति अस्माकं व्याकरणस्य सर्वसम्मतः सिद्धान्तः वर्तते। पुनरपि तत्र संधिकार्य करणात् प्राक् तत्र केषाञ्चित् विषये अस्माकं ज्ञानं प्रयोजनं विद्यते। प्रागेव ज्ञातव्यम् आगमः इति। संधिकार्ये आगमविषये उच्यते। यदि आगम नाम संधिकार्ये यदि कस्यचित् वर्णस्य आगमनम् अर्थात् वर्णात् पूर्वं वर्णात् परं वर्णस्य आदौ वर्णस्य अन्ते वा यदि कस्यचित् वर्णस्य आगमनं संस्थानं जायते तत्र आगमकार्यम्। आगमः मित्रवत् इति कथयन्ति। अर्थात् वर्णस्य आदौ अथवा वर्णस्य अन्ते मित्रवत् वर्णानां यत्र संस्थितिः विद्यते तत्र आगमकार्यं विद्यते। तदनन्तरम् आगमकार्यानन्तरं विद्यते आदेशकार्यम्। आदेश नाम तत्र कस्यचित् वर्णस्य स्थाने अपरस्य वर्णस्य निवेशः, कस्यचित् वर्णस्य स्थाने अपरस्य वर्णस्य प्रयोगः। अतएव उच्यते आदेशः शत्रुवत् इति। एकस्य वर्णस्य स्थाने अपरस्य वर्णस्य प्रयोगः स्यात्
जस्मिन् स्थाने वर्णस्य आदेश तस्य वर्णस्य लोप भविष्यति तस्मिन्नेव स्थाने अपरस्य वर्णस्य कार्यं भविष्यति इति कृत्वा अत्र जायते आदेशकार्यम् आगमकार्यं पुनरपि जायते आदेशकार्यम् आदेशकार्य तदनन्तरं वर्तते एकादेशकार्यम् एकादेशः एकादेश नाम संधि कार्ये एकादेशः जायते अर्थात वर्णयोर्मध्ये पूर्वपर वर्णयोर्मध्ये यदि कस्यचित् एकस्य वर्णस्य एव आदेशः तत्र एकादेश कार्यं जायते अर्थात पूर्ववर्णस्य स्थाने परवर्णस्य स्थाने उभयोस्थाने यदि कस्यचित् एकस्य एव वर्णस्य आदेशः स्यात् तत्र एकादेशे कार्ये पूर्ववर्णस्य स्थितिः न स्थास्यति परवर्णस्यापि स्थितिः न स्थास्यति तदानीम् उभयोर्वर्णयोस्थाने यदेव संहिताकार्यं वर्तते तद्भवति एकादेशकार्यमिति एकादेशकार्यात् अनन्तरं तत्र विद्यते सवर्णकार्यं सवर्ण समानवर्णः सवर्णः अर्थात् संधिकार्ये यदा समानस्य वर्णस्य प्रयोगः जस्मिन् स्थाने वर्णस्य आदेशः भविष्यति यदि तस्यैव वर्णस्य समानवर्णस्य कार्यं तत्र भविष्यति तत्र सवर्णकार्यम् अर्थात् स्थानी विद्यते यस्य तत्र स्थानिकार्ये एकस्य वर्णस्य स्थाने अपरस्य वर्णस्य आदेशः स तु आदेशः कथं भविष्यति वर्णस्य समानवर्णस्य तत्र निवेशः भविष्यति इति कृत्वा तत्र भविष्यति सवर्णकार्यं सवर्णकार्यात् अनन्तरं विद्यते तत्र पूर्वसवर्णकार्यः पूर्वसवर्णकार्यं नाम यदि पूर्वपरवर्णयोर्मध्ये यत्र संहिता विद्यते किं तावत् पूर्वसवर्णः पूर्वसवर्णं नाम पूर्ववर्णस्य स्थाने परवर्णस्य च स्थाने यदि पूर्ववर्णस्य कश्चित् समानवर्णः आदेशः भविष्यति एकादेशः भविष्यति तत्र पूर्वसवर्णकार्यम् अर्थात् पूर्ववर्णस्य परवर्णस्य च संहिताकार्ये पूर्ववर्णस्य यः समानवर्णः तस्यैव समानस्य वर्णस्य सवर्णस्य उभयस्थाने आदेशः भविष्यति इत्यत्र भवति पूर्वसवर्णकार्यम् एवमपि विद्यते परसवर्णकार्यमपि अर्थात् यदि पूर्ववर्णस्य स्थाने परवर्णस्य च स्थाने परवर्णस्य यः सवर्णवर्णः यः समानवर्णः तस्यैव पूर्वपरवर्णयोः स्थाने आदेशः भविष्यति अर्थात् पूर्ववर्ण विद्यते परवर्ण विद्यते पूर्वपरवर्णयोर्मध्ये परवर्णस्य यः समानवर्णः तस्यैव समानस्य वर्णस्य तत्र एक पूर्वपरवर्णस्थाने एकादश भविष्यति इति तत्र परसवर्णकार्यं विद्यते पुनरपि विद्यते पूर्वरूपं कार्यमिति पूर्वरूपं नाम पूर्वस्य यदेव रूपं विद्यते तस्यैव रूपस्य तत्र प्राधान्यं भविष्यति अर्थात् पूर्ववर्णस्य परवर्णस्य च तत्र संहिताकार्यं साक्षात् एव पूर्वपरवर्णयोः स्थाने पूर्ववर्णस्य स्थितिः एव स्थास्यति अर्थात् पूर्ववर्णेन सह परवर्णस्य संहिताकार्यं तत्र यः वर्तते पूर्ववर्णः स एव वर्णः पूर्वपरवर्णयोः स्थाने पूर्ववर्णस्य एकादेशः भविष्यति तत्र विद्यते पूर्वरूपकार्यं तथैव विद्यते पररूपं कार्यं पररूपं कार्यमपि तथैव अर्थात् पूर्वपरवर्णयोर्मध्ये यत्र परवर्णस्य रूपं विद्यते यत् परवर्णस्य रूपं विद्यते तस्य परस्य परवर्णस्य रूपस्य पूर्वपरवर्णयोर्मध्ये संस्थापनम् एकादेशः अर्थात् पूर्ववर्णस्य स्थाने परवर्णस्य च स्थाने उभयस्थाने परवर्णस्य एव निवेशः भविष्यति इति कृत्वा तत्र पररूपं कार्यं विद्यते पररूपं कार्यं भवति तत्र संधिकार्ये परवर्णस्य निवेशः
पुनश्च विद्यते संधिकार्ये प्रकृति स्वरूपम। प्रकृति रूपं नाम पूर्ववर्ण परवर्ण उभयोर मध्ये संधिकार्ये पूर्ववर्ण पूर्ववत् स्थास्यति परवर्णोपि परवत् स्थास्यति। अर्थात पूर्व परवर्णोर मध्ये संधि कार्ये यह पूर्ववर्ण यह परवर्ण विद्यते तथैव स्थास्यति। अर्थात संधिकरणात् पूर्वं पूर्ववर्णस्य जा स्थिति संधिकरणात् पूर्वं परवर्णस्य जा स्थिति आसीत् तत्र संधिकार्येपि करणेपि तथैव रूपं पूर्ववर्णस्य स्थास्यति परवर्णस्य च स्थास्यति इति कृत्वा तत्र पूर्वपरवर्णयोर प्रकृति संधि इति जायते। तत्र पूर्ववर्ण विद्यते अर्थात संधिकार्ये यस्य वर्णस्य पूर्वत्वमिष्यते तस्यैव संधिकार्ये यदि स्थानिरूपेण ग्रहणं भवति तत्र पूर्ववर्ण कार्यं भवति। अर्थात तत्र संधिकार्ये पूर्ववर्णस्य कार्यं यदि भवति तर्हि पूर्ववर्णस्य यदि किञ्चित् परिवर्तनं भवति तत्र पूर्वसन्धिकार्यं यदि परवर्णस्य किञ्चित् परिवर्तनं जायते तत्र परवर्णस्य कार्यम्। अत्र द्रष्टव्य तावत् भवति अस्माकं तत्र पूर्वपरवर्णयोर संधिकार्ये स्थानी यस्मिन् स्थाने कार्यं विधीयते स भवति स्थानी। अर्थात स्थानी भवति तत्र पूर्ववर्णे स्थानं वा उभयो स्थानं यत्र पूर्वपरवर्णयोर कार्यं भवति तत्र पूर्ववर्ण परवर्ण एव स्थानित्येन गृह्यते तत्र। तर्हि स्थानी इत्यस्य गुरुत्वं संधिकार्ये विद्यते। अर्थात स्थानी निर्णयः प्रागेव कर्तव्यः। संधिकार्यात् पूर्वं तत्र स्थानी निर्णयः कर्तव्यः। अत्र पूर्ववर्णस्थानी भवति परवर्णस्थानी भवति पूर्वपरवर्णयोः वर्णयोः एव तत्र विद्यते स्थानित्वं न वा इति तत् प्रागेव तत्र सङ्ग्रहणीयं तदनन्तरं संधिकार्यं कर्तव्यं। तथैव भवति निमित्तकार्यम्। अर्थात यः वर्णः निमित्तत्वेन स्थास्यति निमित्तीकृत्य यदि संधिकार्ये किञ्चित् कार्यं भविष्यति स वर्णः निमित्तवर्णत्वेन तस्य ग्रहणं भविष्यति। अर्थात निमित्तवर्णस्य प्रयोजनं भवति संधिकार्यं सर्वं तस्य निमित्तस्य कारणेन एव सम्भविष्यति। एवं प्रकारेण संधिकार्ये तत्र बहवः नियमाः वर्तन्ते तत्र प्रयोगाः वर्तन्ते। तर्हि संधिकार्यात् पूर्वम् एतत् सर्वं चिन्तनीयमेव। यदि एतत् सर्वम् अस्माकं सङ्कल्पः भविष्यति यदि एतत् सर्वम् अस्माकं चिन्तनं भविष्यति तर्हि संधिकार्यकरणे न किञ्चित् असौविध्यं भविष्यति। तर्हि पश्यामः निषेधोपि विद्यते संधिकार्ये। तर्हि कदाचित् संधिकार्यं प्राप्स्यति तत्र संधिकार्यस्य यदेव कार्यं प्राप्तेपि तत्र संधिकार्यं न भविष्यति इति संधिकार्यस्य तत्र निषेधः। संधिकार्ये वर्णानां लोपः अपि जायते संधिकार्ये वर्णानाम् आगमोपि जायते। एवं सर्वम् आकल्य संधिप्रकरणे अस्माकं चिन्तनं कर्तव्यम्। अर्थात संधि इति एका संहिता इति एका प्रक्रिया वर्तते। जा प्रक्रिया तत्र बहुत्र विद्यते सर्वत्र एव व्यवहार प्रसंगे संधिकार्यस्य व्यवहार बहुत्र जायते। अतएव संधिकार्यस्य निर्णयः अस्माभिः कर्तव्यः वर्तते। प्रागेव अस्माभिः यदेव आलोचितं तत्सर्वं संधिकार्यस्य एकं सामुदायिकं रूपं वर्तते। तमेव विचिन्त्य अस्माकं संधिकार्यस्य प्रचलनं स्यात् चेत् संधिकार्ये न किञ्चित् असौविध्यं भविष्यति। अत्र सर्वेषां कृते मम धन्यवादाः वर्तन्ते। यदि संधिकार्यविषये कोऽपि प्रश्नः वर्तते तर्हि अत्र प्रकरणे अस्माकं तत्र भ्रम्यभाषा विद्यते तेनैव भ्रम्यभाषाद्वारा अस्माभिः सह सम्पर्कः कर्तव्यः इति। सर्वेषां कृते अभिनन्दनं धन्यवादः। नमो नमः।